शतेनेभिर्दवारग्यो सहस्रेणेभिरुपायाहि यज्ञम् वायो अस्मिन् सवने मादाय सवाजूयं पात स्वस्तिभिः सदा नः सम्प्रते तावामानस्तानो गोविप्राताः प्रजावन्तः साचे महि शानं जगतस्तस्थो विस्पतिन्द्रियं जिन्नवामावासे होमाहे भयं भूगानो दधाभ्येदसामस्तप्रेदे रक्षे वायुरादब्धः स्वस्ताये रुद्रामे हना भगवता सवृत्रहत्ये भरहूतौ सजोघाः जह सज्ञो सातेस्तु वाते धाहि पुजर इन्दर ज्येष्ठा असमाउ अवन्तु देवाः परिदेविनो भवान् ऋक्षराणि वेशानि गच्छानः शर्म स्परताः